अथ 62तमः सर्गः। सीतामपश्यन् धर्मात्मा शोकोपहतचेतनः विललापमहाबाहू रामः कमललोचनः। पश्यन्निव च ताम् सीतामपश्यन्मन्मथार्दितः। उवाच राघवो वाक्यम् विलापाश्रय दुर्वचम् त्वमशोकस्य शाखाभिः पुष्पप्रियतरा प्रिये आवृणोषि शरीरम् ते मम शोकविवर्धनी। कदलीकाण्डसदृशौ कदल्या संवृता बुभौ ऊरू पश्यामि ते देवि नासि शक्ता निगूहितुम्। कर्णिकारवनम् भद्रे हसन्ती देवि सेवसे अलम् ते परिहासेन मम बाधावहेन वै। विशेषेणाश्रमस्थाने हासोऽयम् न प्रशस्यते अवगच्छामि ते शीलम् परिहासप्रियम् प्रिये। आगच्छत्वम् विशालाक्षि शून्योऽयमुटजस्तव सुव्यक्तम् राक्षसैः सीता भक्षिता वा हृतापि वा। न हि सा विलपन्तम् मामुपसम्प्रैति लक्ष्मण एतानि मृगयूथानि साश्रुनेत्राणि लक्ष्मण। शंसन्तीव हि मे देवीम् भक्षिताम् रजनीचरैः हाममार्ये क्व यातासि हासाद्विवरवर्णिनी। हासकामाद्य कैकेयी देवि मेद्य भविष्यति सीतया सह निर्यातो विना सीतामुपागतः। कथम् नाम प्रवेक्ष्यामि शून्यमन्तःपुरम् मम निर्वीर्य इति लोको माम् निर्दयश्चेति वक्ष्यति। कातरत्वम् प्रकाशम् हि सीतापनयनेन मे निवृत्तवनवासश्च जनकम् मिथिलाधिपम्। कुशलम् परिपृच्छन्तम् कथम् शक्ष्ये निरीक्षितुम् विदेहराजो नूनम् माम् दृष्ट्वा विरहितम् तया। सुता विनाशसन्तप्तो मोहस्य वशमेष्यति अथवा न गमिष्यामि पुरीम् भरतपालिता। स्वर्गोऽपि हि तया हीनः शून्य एव मतो मम तन्मामुत्सृज्य हि वने गच्छायोध्यापुरीम् शुभाम्। न त्वहन्ताम् विना सीताम् जीवेयम् हि कथञ्चन। गाढमाश्लिष्य भरतो वाच्यो मद्वचनात् त्वया अनुज्ञातोऽसि रामेण पालयेति वसुन्धराम्। अम्बा च मम कैकेयी सुमित्रा च त्वया विभो कौसल्या च यथा न्यायमभिवाद्या ममाज्ञया। रक्षणीया प्रयत्नेन भवता सूक्तचारिणा सीतायाश्च विनाशोऽयम् मम चामित्रसूदना। विस्तरेण जनन्या मे विनिवेद्यस्त्वया भवेत् इति विलपति राघवे तु दीने वनमुपगम्यतया विना सुकेश्या। भयविकलमुखस्तु लक्ष्मणोऽपि व्यथितमना वृषमातुरो बभूव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 62तमः सर्गः।